अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। महालक्ष्मीं परेश्वरीं। अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। महालक्ष्मीं परेश्वरीं।
अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं। महालक्ष्मीं परेश्वरीम्। अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम्। महालक्ष्मीं परेश्वरीम्।
स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं महालक्ष्मीं परेश्वरीं अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं महालक्ष्मीं परेश्वरीं अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे
श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं महालक्ष्मीं परेश्वरीं अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं महालक्ष्मीं परेश्वरीं अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं
त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् महालक्ष्मीं परेश्वरीम् अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीम् महालक्ष्मीं परेश्वरीम् अनाद्यानन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे
व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याव्यन्यवस्थितं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं अन्तर्याम्यात्मना विश्वमापूर्वहृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं भुक्तिं मुक्तिं च दातुं वै संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परेश्वरीं महालक्ष्मीं परेश्वरीं अनाद्यानन्तरूपां त्वां जननीं सर्व